సంకల్పాన్ని చేయండి సంకల్ప విధానం తెలియని వారు అమ్మవారిని ప్రార్థన చేయండి ఎల్లారూ సంకల్ప ముద్రల వకాంతకొంగో ఉంగలోడియ గోత్రం నామధేయ నక్షత్రం కుటుంబతల ఎల్లారూడియ నామధేయ నక్షత్రం మనసుల ఒరువాటి స్మరణ పన్నుంగో సంకల్ప విధానం తెలిజవా సంకల్పత పన్నుంగో సంకల్ప విధానం తెలియాదవా తాయార ప్రార్థన పన్నుంగో సర్వేషాం భక్తజనానాం క్షేమస్థైర్య విజయ వీర్య అభయ ఆయురారోగ్య ఐశ్వర్య అభివృద్ధ్యర్థం ధర్మార్థ కామ్యమోక్ష చతుర్విధ ఫలపురుషార్థ సిద్ధ్యర్థం మనోవాంఛత ఫలసిద్ధ్యర్థం రాజద్వారే సర్వకార్య అనుకూలత సిద్ధ్యర్థం आरोग्य दृढ़गात्र वज्रशरीराभिवृद्ध्यर्थं लोकक्षेमार्थं श्रीपद्मावती श्रीनिवास कृपाकटाक्ष सिद्ध्यर्थं कल्याण महोत्सवं आचार्य मुखेन अद्य करिष्ये सर्वं श्री वेंकटेशार्पणमस्तु गोविंदा गोविंदा
్రధారేణ్యప్నంతుమాజాపత్యం పవిత్రం గోద్యామకోహిరణ్మయం బ్రహ్మ విదో వయం బ్రహ్మ పుణీమహేసునీతి సహమాపునాదో శ్రుత్యావరుణస్య మేచ్చరాజా ప్రమృణాభిప్నాతుమాదవేదామోర్జగ్యాపునాతుయజ్ఞాయాజ్ఞపతకే స్వస్తిరసునః ध्वंजिगातु भेषजं सन्नो अस्तु द्विपदे संचतुष्पदे शांति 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 అగ్నయే స్వాహ ఆ మేధాయై మనసే అగ్నయే స్వాహ ఆ దీక్షాయై తపసే అగ్నయే సరస్వతి భూష్ణే అగ్నయే స్వాహ ఆ ఆపః బృహదే విశ్వసంభవ ఇది విశ్వసంభవ పృథివీ దిద్యా వా పృథివీ గురు అంతరిక్ష హవిషా వృషాతు స్వాహా విశ్వే దేవస్య నేతో మర్తః వృణీత సఖ్యం విశ్వే రాయః యుమ్నాం వృణీత పుష్యసే స్వాహా రిక్షామయో రిక్షామయో శిల్పేతి సాతేతి వామ్యేతి లభేతే ఇతి మహాపాతం ఏది అస్య యజ్ఞస్య ఉద్రచ ఇత్యుదృచః ఇమాం ధియం శిక్షమాణస్య దక్షం వరుణా సమితి శిశాధియయా అదితి విశ్వా దురితే దిదుః ఇదా తరేమార్మాణమితి సుధర్మాణం అదితి నావం రుహేమా ఓర్గ అసి ఆంగిరసి ఓర్ణం రధా ఇత్యోర్ణ ఓర్జం మే యచ్చా మహాహిగంసి శర్మ అసి శర్మ యజమానస్య శర్మ మే యచ్చ నక్షత్రాణాం మహా అధికాశాద్ బాహి ఇంద్రస్య యోనిః అసి మా మహాహిగంసి స్వాస్యాయ ఇది సోస్యాయై సువిప్లాభ్యగితి సువిప్లాభ్యాషధీభ్యగిత్యోషధీభ్యవస్థాస్థావనస్పతి ఉదృచయ్యం మనసా స్వాహా పృథివీభ్యామిది వా పృథివీభ్యాం స్వాహా గురోహ అంతరిక్షాత్ స్వాహా యజ్ఞం పాతా దేవేతి రభే ధియం మనామహే సుమృళీకామితి సోమృళీకాం
अविष्टये वर्चोधामिति वर्चहाधाम यज्ञवाह समिति यज्ञादासं सुपारेति सुपारा महासते वसे ये देवाः मनोजादा इति मनः जादाः मनो यजति मनः सुदक्षा इति सुदक्षाः दक्षविदार इति दक्षाविदारः ते नः पान्तु ते नः अवन्तु तेभ्यः नमः तेभ्यः स्वाहा अग्ने त्वां श्रुति जाग्रे वयं श्रुति वन्दिषीमहे गोपाय नः प्रत्यजे प्रबुध इति प्रबुधे नः पुनः त्वम् अग्ने व्रतपा इति व्रतपाः असि देवः त्वं यज्ञेषु इत्यः विश्वे देवाः अभिधिमा यदि अवसन्ने पूषा कन्या सोमः देवः वसो वृताेति वसो तवारास्वायते स्मायेति भूयः भरमा प्रणन्न पूर्त्यापीति मा अहम् आयुषा चन्द्रम् असि मम भोगाय असि मम भोगाय भव उस्रा असि मम भोगाय भवाहयः असि मम भोगाय भव चागः असि मम भोगाय भव मेषः असि मम भोगाय भव वाजवे स्वाहा वरुणाय त्वा निरुद्याय निहेरतिः त्वाहा रुद्राय त्वाहा देवीः अपः अपहां नवतयः ऊर्मिः हविषः इन्द्रिया वानितेन्द्रिया वाने मदिन्दमः तं वहामा अवेति क्रमशम् अच्छिन्नं तन्तं पृथिव्याः अन्विति केशं भद्राद् अभिति श्रेयः बृहस्पतिः प्रयेतेति पुरः एता ते अस्तु अथ इमवेति स्यापरे एति पृथिव्याः आरे शत्रून् हि सर्ववीर इति सर्ववीरः चेति इदम् अगण्मा देवयजनमिति देव पृथिव्याः विश्वे देवाः यत् अजुषन्द्रा पूर्वे दृक्सामाभ्यामित्रिक्सामाभ्याम् यजुषा सन्तरन्त इति सन्तरन्तः रायः पोषेणा समिति इषा मदेवा शुक्रतनोः इदं वर्चः तया समिति भवभाजम् गच्छाजोः असि धृता मनसा जुष्टा विष्णवे तस्याः ते सत्यसवस इति सत्यासवसः प्रसव इति प्रसवे वाचः यन्त्रम् असि स्वाहा शुक्रम् असि अमृतम् असि वैश्वदेवमिति वैश्वहमिः सूर्यस्य चक्षुः येति अरुहम् अग्नेः अक्ष्णः कनीनिका यत् एतसेभिः ईयते राजमानः विपश्चिता आचित् असि दक्षिणा असि यज्ञया असि क्षत्रिया असि अदितिः असि उभयदशीर्णिभयदः शीर्णी सा अह सुप्राचीति सुप्राचीः सुप्रतीचीति समिति भवा मित्रः त्वा पदि बध्नातु कोशा अध्वनः पातु इन्द्राय अध्यक्षायेत्यधि अक्षाय माता मन्यता अन्विति पिता अन्विति भ्राता असगर्भ्य इति सा गर्भ्यः अन्विति सखा असोच्छ इति सा योच्छः सा देवी देवम् अच्छाहि इन्द्राय सोमम् रुद्रः वा एति वर्तयतु मित्रस्य पथा स्वस्ति सोमसखेति सोमः पुनः एति
सह रैया वस्वे असे रुद्रा असे अदिति असे आदित्या असे शुक्रा असे चंद्रा असे बृहस्पति त्वा सुन्ने रन्वतो रुद्रः यदि चिकेतो पृथिव्या त्वा मोर्धन यदि जिघर्मि देव यजन इति देवा यजने घटवती घटाक्षरादय अहम रक्षस ग्रीवा अभी ग्रामीय अस्मेष्टीय वयं द्वेष्म इदम् अस्य ग्रीवाः अभिदे गन्धामि अस्मैति रायः द्वेति रायः द्वते राजः समिति देवी देव्या उर्वश्या अस्य स्वातस्ति मे सुरेदा दधाना वीरं संप्रसेति सेवा अहं भायः पोषेणामीति अगंसाते अगंसः पृच्छताहं परुषा परुः गन्धः कामम् अवतो मदाय रसः अमात्यः असि शुक्रः अभिदित्यं देवं समितारम् ओन्याः कविक्रतुमिति कवि अर्चामि सत्यसवसमिति सत्यसवसम् रत्नधामिति रत्नधाम् अभिदि प्रियं मतिम् ऊर्ध्वा यस्य अमतिः भाः सवीमणि हिरण्यवाणिरिधिरण्य अमिमिता सुक्रतुरिति सुक्रतुः कृपा शुभः प्रजाभ्यैति प्राभ्यः स्वाहा प्राणायेति प्राणाय स्वाहा प्राणायेति वि अनाय स्वाहा प्रजा इति प्राजाः त्वाम् अनु प्रेति अनेहे प्रजा इति प्राजाः त्वाम् अनुप्रेति अनन्तो ऊर्जस्वन्दं वयस्वन्दं वीत्यावन्तमिति वीत्यावन्तम् अभिमातिशाहमित्यभिमाति शुक्रं ते शुक्रेण क्रीणामि चन्द्रं चन्द्रेण अमृतम् अमृतेन रम्य गोः अस्मे इति तपसः तनोः असि प्रजापतेरिति प्रजापतेः वर्णः तस्याः तेः सहस्रपोषमिति सहस्रमेण वसुना क्रीणामि अस्मे इति तेः बन्धो मयि तेः राजः सगन्ताः अस्मे इति ज्योतिः सोमविक्रयिणीति सोमाविक्रयिणी तमः मित्रा नः इति सुमित्रधा इति सुमित्रधाः इन्द्रस्य पुरं यदि विशा दक्षिणं कुशन् कुसन्तं श्योनः श्योनं स्वान भ्रज अङ्गारे अम्भारे हस्ता कृशान विधि कृशानो ते वः सोमक्रयणा इति सोमक्रयणाः तान् रक्षध्वं मा महादभन् स्वायुषेति सो आयुषा उदिति ओषधीनां रसेन उदिति पत्यन्यस्य सुष्मेण उदिति अस्तामृतान् अनु अन्तरिक्ष अन्विति अदित्याः सदः असि अदित्याः सदः येति सीता अस्तभ्रात् जां वृषभा अन्तरिक्षम् अमिमीता परिमाणं पृथिव्याः येति असीदत् विश्वानि सम्राटि सम्राट् विश्वायत् तानि वरुणस्य व्रतानि वनेषु इति अन्तरिक्षां तदानावाजम् अर्वत्सित्यर्वत् सोपयः अग्नियासो हृत्स्विति वरुणः वीक्षो अग्निं दिवि सूर्यम् अदधाते सोमम् अद्रौ उदिति उक्त्यं जातवेदसमिति जाता वेदसं देवं वहन्ति
केतव दृशे विश्वाय सूर्य उस्रौ केतीत धोरषा विदिधो अनश्रुति अविरहना विद्यविराहन ब्रह्मचोदना विधि ब्रह्म वरुण से स्कंभनम असी वरुण से स्कंभ सज्जन मिधि स्कंभ सज्जनम असी प्रत्यस्त प्रति अस्थ वरुण से पाशा प्रेति च वस्वा भुवादे विश्वानी परिवरी परी परी विदे परिपंचन परिपंचन विदन्दे वृका अघायव इत्यघायव मा गंधर्व विश्वा विश्वा येति दघदेशेन भूत्वा परेति पता यजमानस्य नः गृहे सर्गस्कृतम यजमान सेनीति स्वस्ति असी अभी पंचा अगस्महे स्वस्ति गाति स्वस्ति गाएन विश्वा परीति द्विषा वृणक्ति विंदते वसु नम मित्र वरुण से चक्षसे महादेवाय तदे ऋतां सपर्यता दूरे दृश इति दूरे दृशे देवजाताय केतवे दिवः पुत्राय सूर्याय सर्गं सदा वरुणस्य स्कम्भनम् असि वरुणस्य स्कम्भसर्जनमिति स्कम्भ असि उन्मुक्त इत्युतो मुक्तः वरुणस्य पाशाः। विष्णवे त्वा सेनाय त्वा सोमभृतैति सोमाभृते विष्णवे त्वा याते धामानि हविषा यजन्ति ताते विश्वा परिभूरिति परिभूः हस्तो यज्ञं गयस्फान इति गयस्फानः प्रतरण इति प्रातरणः सुवीर इति सुवीरः अवीरहे वीरः प्रेति चरा सोम दुर्याने अदित्याः सदः असि अदित्याः सदः येति सीता वरुणः असि सीताव्रतः वरुणम् असि संयोरिति संयोः देवानाम् सख्यात् मा देवानाम् अवसः आपदय इत्यापदये त्वा गृह्णामि परिपादय इति परिपदये त्वा गृह्णामि तनो न प्रैति तनो न त्रे त्वा गृह्णामि सक्वराय त्वा गृह्णामि सक्मन्ने वोजिष्ठाय त्वा गृह्णामि अनाधृष्टमित्यनाधृष्टम् असि अनाधृष्यमित्यना
धृष्यं देवानां ओजः अभिषस्तेऽन्यमित्यनभिषस्तेऽन्यम् अन्विति मे दीक्षा दीक्षापतिरिति दीक्षापतिः मन्यतामन्विति तपः तपस्पतिरिति तपः अञ्जसा सत्यम् उवेति केशम् सुविदे सरित्यकंसः अकंसः ते देवासोमायेति व्यायता इन्द्राय एकधनविद इत्येकधन विदेयेति तुभ्यम् इन्द्राप्यायता एति त्वम् स्वायेति प्यायया सखीने संज्ञा स्वस्ति ते देव सोमा सुत्यामसीयेष्टहारायाः प्रेति इषे भगाय रतम् रुद्रवादिभ्य इत्यर्थवादिभ्यः नमः दिवे नमः पृथिव्यै अग्ने व्रतपदैर्व्रता त्वं व्रतानां व्रतपतिरिति व्रतापतिः असीया मम तनोः येषा सा त्वयि या तव तनोः इयं सा मयि सह नौ रुद्रया तनोः दया नः पाहि तस्याः ते स्वाहा आया ते अग्ने अयाशयेत्ययाशयाशयेति रजाशया हराशयेति हराशया तनोः वर्षिष्ठा कक्वरेष्ठेति कक्वरे वचः अवेति अवधिं त्वेषाम् वचः अपेति स्वाहा वित्तायनीति वित्तायने मे असि दिग्धायनीति दिग्धायने मे असि अवतात् महानासिदाम् अवतात् महाव्यथितं विदेहे अग्ने अङ्गिरहायः अस्यां पृथिव्याम् असि आयुषा नाम्ना येति हि यत् ते अनाधृष्टमित्यना नामायज्ञियं तेन येति दधे यज्ञियं तेन त्वा येति दधे अग्ने अङ्गिरहायः द्वितीयस्याम् द्वितीयस्याम् पृथिव्याम् असि आयुषा नाम्ना येति हि यत् ते अनाधृष्टमित्यनाधृष्टं नाम यज्ञियं तेन त्वा येति दधे शिखं हे असि महिषेः असि उरो उरुते यज्ञपतिरिति यज्ञपतिः प्रथताम् ध्रुवा असि देवेभ्यः सुन्धस्वा देवेभ्यः इन्द्रघोष इति इन्द्रघोषः वसुभिरिति वसुभिः पुरस्तात् पातु मनोजवाहिति मनः जवाहा पितृभिरिति पितृभिः दक्षिणतः पातु प्रजेता इति प्राजेताः त्वा रुद्रैः पश्चात् पातु विश्वकर्मेति विश्वकर्मा त्वा आदित्यैः उत्तरत इत्युत्तरतः पातु सुगम्हेः असि सपत्नसाहीति सपत्नसाही स्वाहा आसगम्हेः असि सुप्रजावनिरिति सुप्रजावनिः स्वाहा आसगम्हेः असि रायस्पोषवनिरिति रायस्पोषवनिः स्वाहा आसगम्हेः असि आदित्यवनिरित्यादित्या स्वाहा आसगम्हेः असि येति वः देवान् देवयतैति देवायते यजमानाय भूतेभ्यः त्वा विश्वायुरिति विश्व आयुः असि पृथिवीं दृगम्हा ध्रुवक्षिदिति ध्रुव क्षित् असि अन्तरिक्षं दृगम्हा अच्युतक्षिदित्यच्युतक्षित् असि दिवं दृगम्हा भस्म असि अग्नेः पुरीशम् असि इञ्जते मनः उत धियः विप्राः विप्रस्य बृहतः विप्रश्चितः वीति होत्राः दधे वयुना विदिति वयुना
विदेकः इति महि देवस्या सवितुः परिस्तुतिः सुवाक् इति सुवाक् देवदुर्याः इति वद देवश्रुता विदिदेवश्रुतौ देवेषु येति घोषेताहं येति नः वीरः जायतां कर्मण्यः सर्वे अनुजीवा मेत्यनो जीवा मायः बहूनाम् असत् वशी इदं विष्णुः वीति चक्रमे त्रेधा नीति दधे पदं समूढमिति साम् ओढम् अस्य पागुं सुरे रावती इति रावती धेनुमती इति धेनु हि भूतं सूयवसिनी इति सूयवसिनी मनवे सस्येति अस्कप्नाते रोदसी इति विष्णोः येते इति दाधार पृथिवीम् अभिदः मयूखैः प्राची इति प्रेति इदम् अध्वरम् कल्पयन् इति भूतं यज्ञं अयतं माजीक्वरतम् अत्र रमेधां वर्ष्मन्ने पृथिव्याः दिवः वा विष्णो उत पृथिव्याः महः वा विष्णो उत वा अन्तरिक्षात् हस्तौ बहुभिरिति बहुभिमसव्यैः आप्रेति यच्छात् दक्षिणात् इति उत सव्याद् विष्णानगम् यः पार्थिवानि विममैति विममे यः अस्कभागत उत्तरमेत्युदरम् तथस्तमिति सार्थम् चक्रमाणैति विचक्रमाणः त्रेधा उरुगाय इत्युरुगायः असि विष्णाः पृष्ठम् असि विष्णाः स्न्यप्रे इति सः विष्णाः असि विष्णाः ध्रुवम् असि वैष्णवम् असि विष्णवे राजा इव अमवानित्यमवानिभेन दृष्वीम् अन्विति त्रासिरिं द्रोणामः अस्ताः असि विद्या रक्षसः तविष्ठैः आसुया वदन्ति अन्विते सुशाकृता सोऽशुचानः तपोगंसि जुह्वा पतङ्गान् असन्ति दैत्यसंदितः वीते सृजा विश्वक् उल्काः प्रदेति स्वसः वीति सृजातोर्नितमयितोर्णे भव पायोः विषः अस्याः अलब्धायः नः दूरे अघसगं दैत्यघ सगं सहायः अन्ति अग्ने माकिहिते दधर्षित् उदिति अग्ने तिष्ठ प्रतीयेति तनुष्वानिति अमित्रान् ओषधात् दिग्महे दैति दिग्मानः अरादेव समिधानेति संयधानाचक्रे निजातं रक्षि अतदा न शुष्कं ओर्ध्वः भव प्रदीति विद्यादिति अस्मद् आविः देव्याने अग्ने अवेति स्थिरा तनुहि यासुजुना रामेम् अजामेम् हेति मृणेहि शत्रून् सह ते जानाति सोमतिं यविष्ठायः इव ते ब्रह्मणे गातुम् ऐरते विश्वानि अस्मि सुदिनानि इति सोदिनानि रायः जुम्नानि हर्यः विधिनुरः अभीति ज्योतिसाहायत् अग्नेः अस्तु सुभग इति सुदानुरिति सुदानुः यः नित्येन हविषा आयः उच्छैः विप्रीषति स्वे आयुषि दुरो न इति दुः ओने विश्वा आयत् अस्मैति सुदिनेति सुदिना सा असत् इष्टिः अर्चामि ते समधिमिति सोमतिं घोषि अर्वाक्समिति ते वावादाचरता से यो वशीयायत्सम्भूतं भूतं
रुद्रकेतु प्रभानाभान् संभान् ज्योतिष्माघस्तेजस्वानादभगस्तपन्नभितपन्न रोचन रोचमानशोभनशोभमान कल्याणाः।
इति सोरथाः मर्जये मा अस्मै इति क्षत्राणि धारजेः अन्विति जूर्णेह त्वा भूरियेति चरेति उपेति त्मन्नस्तरिति दोषावस्तः दीदिवागुंसम् अन्विति क्रीडन्तः त्वा सुमनस इति सोमनसः सवे मा अभीति जुम्ना तश्चिवागुंसः यः त्वा स्वस्व इति अश्वः सुहिरण्य इति सो हिरण्यः अग्ने वयाति वसुमते दिवसो रथेन तस्य त्राता भवसि तस्य सखा आतिथ्यम् आनुषके महारुजामि वचः भिन्दद महाविदोः गौतमात् अन्विति याय त्वं नः अस्य स्वप्ना तरणयः सुसेवा इति सुसेवा आह अतन्द्रासः अवृकाः अश्रमिष्ठाः ते वायवः सध्रियञ्जः निषज्येति निसज्जा अग्ने तव नः त्वान्तो अमोराये वायवः मामधेयम् ते अग्ने पश्यन्तः त्वरितादतिदुः इतात् अरक्षन् ररक्षतान् सुकृत इति सुकृतः विश्ववेदा दीप्सन्तः यत् रिपवः नाः पूर्णाहुतिमुत्तमाम् करोति सर्वं वै पूर्णाहुतिः सर्वमेवाप्नोति अथोऽयं वै पूर्णाहुतिः अस्यामेव प्रतिष्ठते नारायणाय विद्महे वासुदेवाय धीमहि
अन्ना विष्णु प्रचोदयात् स्वाहा महादेव्यै च विद्महे विष्णुपत्न्यै च धीमहि अन्ना लक्ष्मी प्रचोदयात् स्वाहा Ha ha ha!